ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणं किष्किन्धाकाण्डं 12 सर्गः। सुग्रीवप्रत्ययदानम्। एतच्च वचनं श्रुत्वा सुग्रीवेण सुभाषितं प्रत्ययार्थं महातेजाः रामो जग्राह कार्मुकम् सगृहीत्वा धनुर्घोरं शरमेकं च मानदः सालम् उद्दिश्य चिक्षेप ज्यास्वनै पूरयन् दिशः सविसृष्टो बलवता बाणस्वर्णपरिष्कृतः भित्त्वा सालान् गिरिप्रस्थं सप्तभूमिं विवेशः प्रविष्टच्च मुहूर्तेन दरां भिद्ध्वा महाजवः निष्पत्य च पुनस्तूर्णं स्वतूणीं पुनराविशत् तान् दृष्ट्वा सप्त निर्भिन्नान् सालान् वानरपुङ्गवः रामस्य शरवेगेन विस्मयं परमं गतः समूर्ध्नान्यपतद्भूमौ प्रलम्बीकृतभूषणः सुग्रीवपरमप्रीतः राघवाय कृताञ्जलिः इदं चोवास धर्मज्ञं कर्मणा तेन हर्षितः रामं सर्वास्त्रविदुषां श्रेष्ठं शूरमवस्थितं सेन्द्रानपि सुरान् सर्वान् त्वं बाणैः पुरुषर्षभ समर्थ समरे हन्तुं किं पुनर्वालिनं प्रभो येन सप्त महासालाः गिरिर्भूमिश्च दारिताः बाणेनैकेन काकुस्थ स्ताता ते कोरनाग्रतः अद्य मे विगतः शोकः प्रीतिरद्य परा मम सुहृदं त्वां समासाद्य महेन्द्रवरुणोपमं तमद्यैव प्रियार्थं मे वैरिणं भ्रातृरूपिणं वालिनं जहि काकुस्थ मया बद्धोऽयमञ्जलिः ततो राम परिष्वज्य सुग्रीवं प्रियदर्शनं प्रत्युवाच महाप्राज्ञः लक्ष्मणानुमतं वचः अस्माद् गच्छेम किष्किन्धां क्षिप्रं गच्छ त्वमग्रतः गत्वा चाह्वय सुग्रीव वालिनं भ्रातृगन्धिनं सर्वे ते त्वरितं गत्वा किष्किन्धां वालिनः पुरीं वृक्षैरात्मानमावृत्य व्यतिष्ठन् गहने वने सुग्रीवो व्यनदद्घोरं वालिनोह्वानकारणात् गाढं परिहितो वेगाद् नादैर्बिन्दन्निवाम्बरं तं श्रुत्वा निनदं भ्रातुः क्रुद्धो वाली महाबलः निष्पपाद सुसंरब्धः भास्करोस्ततटादिव ततः सुतुमुलं युद्धं वालिसुग्रीवयोरभूत् गगने ग्रहयोर्घोरं बुधाङ्गारकयोरिव तलैरशनिकल्पैश्च वज्रकल्पैश्च मुष्टिभिः जग्नदुः समरेऽन्योन्यं भ्रातरौ क्रोधमूर्छितौ ततो रामो धनुष्पाणिः तावुभौ समुदीक्ष्यतु अन्योन्यसदृशौ वीरौ उभौ देवा विवाश्विनौ यन्नावगच्छत् सुग्रीवं वालिनं वापि राघवः ततो न कृतवान् बुद्धिं मोक्तुमन्तकरं शरम् एतस्मिन्नन्तरे भग्नः सुग्रीवस्तेन वालिना अपश्यन् राघवं नाथं ऋष्यमूकं प्रदुद्रुवे क्लान्तो रुधिरसिक्ताङ्गः प्रहारैर्जर्जरीकृतः वालिना विधृतक्रोधात् प्रविवेश महावनं तं प्रविष्टं वनं दृष्ट्वा बाली शापभयार्दितः मुक्तो ह्यसि त्वमित्युक्त्वा सन्निवृत्तो महाद्युतिः राघवोऽपि सह भ्रात्रा सह चैव हनूमता
तदेव वनमागच्छद् सुग्रीवो यत्र वानरः तं समीक्ष्य गदं रामं सुग्रीवः सह लक्ष्मणं ह्रीमान् दीनमुवाचेदं वसुधामवलोकयन् आह्वयस्वेति मामुक्त्वा दर्शयित्वा च विक्रमं वैरिणा गादयित्वा च किमिदानीं त्वया कृतं तामेव वेलां वक्तव्यं त्वया राघव तन्वदः बालिनं न निहन्मीति ततो नाहमितो व्रजे तस्य चैवं ब्रुवाणस्य सुग्रीवस्य महात्मनः करुणं दीनया वाचा राघवः पुनरब्रवीत् सुग्रीव श्रूयतां ताद क्रोधश्च व्यपनीयतां कारणं येन बाणोऽयं न मया स विसर्जितः अलङ्कारेण वेषेण प्रमाणेन गतेन च त्वं च सुग्रीववाली च सदृशौ स्तः परस्परं स्वरेण वर्चसा चैव प्रेक्षितेन च वानर विक्रमेण च वाक्यैश्च व्यक्तिं वां नोपलक्षये ततोऽहं रूपसादृश्यात् मोहितो वानरोत्तम नोत्सृजामि महावेगं शरं शत्रुनिबर्हणं जीवितान्तकरं घोरं सादृश्यात् विशङ्कितः मूलगादो न नौषाद्धि द्वयोरपि कृतो मया त्वयि वीरे विपन्ने हि अज्ञानाल्लाघवान् मया मौढ्यं च मम बाल्यं च ख्यापितं स्याद्धरीश्वर दत्ताभयवदो नाम पातकं मगदुच्यते अहं च लक्ष्मणश्चैव सीता च वरवर्णिनी त्वदधीना वयं सर्वे वनेऽस्मिन् शरणं भवान् तस्माद्युध्यस्व भूयस्त्वं मामा शङ्कीच्छ वानर अस्मिन् मुहूर्ते सुग्रीव पश्य वालिनमाहवे निरस्तमिषुनैकेन वेष्टमानं महीतले अभिज्ञानं कुरुष्व त्वम् आत्मनो वानरेश्वर येन त्वामभिजानीयां द्वन्द्वयुद्धमुपागतं गजपुष्पीमिमां पुल्लाम् उत्पाट्य शुभलक्षणां कुरु लक्ष्मणकण्डेस्य सुग्रीवस्य महात्मनः ततो गिरितटे जाताम् उत्पाट्य कुसुमाकुलां लक्ष्मणो गजपुष्पीं तां तस्य कण्डे व्यसर्जयन् सतया शुशुभे श्रीमान् लतया कण्डसक्तया मालयेव बलाकानां ससन्ध्य इव तोयदः विभ्राजमानो वपुषा रामवाक्यसमाहितः जगाम सह रामेण किष्किन्धां वालिपालिता। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सुग्रीवप्रत्ययदानं नाम 12 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।